तृतीयस्कन्धः अथ त्रयोदशोऽध्यायः 13th chapter from sloka 1. Sri Shuka uvacha Vishamya vacham vadado muneः punyatamaam nripa भूयः पप्रच्छ कौरव्यः वासुदेव कथादृतः विदुर उवाच स वै स्वायम्भुवः सम्राट् प्रियः पुत्रः स्वयम्भुवः प्रतिलभ्य प्रिया पत्नीं किं चकार ततो मुने चरितं तस्य राजर्षेः आदिराजस्य सप्तमा चरितं तस्य राजर्षेः आदिराजस्य सप्तमा ब्रूहि मे श्रद्धाधानाय विश्वक्सेनाश्रयो ह्यसौ श्रुतस्य पुंसां सुचिरश्रमस्य नन्वञ्जसा सूरिभिरीडितोऽर्थः यत्तत्गुणानुश्रवणं मुकुन्दपादारविन्दं हृदयेषु येषाम् श्री शुक उवाच इति ब्रुवाणं विदुरं विनीतम् सहस्रशीर्ष्णः चरणोपधानम् प्रहृष्टरो
भगवत्कथायाम् प्रणीयमानो मुनिरभ्यचष्ट मैत्रेय उवाच यदा स्वभार्यया साकं जातस्वयंभुवो मनुः प्राञ्जलि प्रणतश्चेदं वेदगर्भम् अभाषत त्वमेकः सर्वभूतानां जन्मकृद्वृत्तिदः पिता अथापि नः प्रजानान्ते शुश्रूषा केन वा भवेत् तद्विधेहि नमस्तुभ्यं कर्मस्वीड्यात्मशक्तिषु यत्कृत्वा इह यशो विश्वग अमुत्र च भवेत् गतिः ब्रह्म उवाच प्रीतस्तुभ्यमहं तात स्वस्ति स्याद्वां तितिक्ष्वर यन्निर्व्यलीकेन हृदा शादिमेत्यात्मनार्पितम् एतावत्यात्मजैर्वीर कार्या हि अपचितिर्गुरौ शक्त्या प्रमत्तै गृह्येत सादरं गतमत्सरैः
तत्त्वम् अस्याम् अपत्यानि सदृशानि आत्मनो गुणैः उत्पाद्य शासधन्मेन गामज्ञैः पुरुषं यज परं शुश्रूषणं मह्यं स्यात् प्रजा रक्षया नृप भगवान् ते प्रजाभर्तुः ऋषिकेशो नु तुष्यति तेषां न तुष्टो भगवान् यज्ञलिङ्गो जनार्दनः तेषां श्रमो हि अपार्थाय यदात्मानादृतः स्वयम् मनुरुवाच आदेशेऽहं भगवतः वर्तेयामि इव सूदन स्थानं तु इहानुजानीह प्रजानां मम च प्रभो यदोकः सर्वसत्त्वानामहीमग्नामहाम्भसि अस्या उद्धरणे यत्नः देवदेव्या विधीयताम् मैत्रेय उवाच परमेष्टि त्वपामध्ये तथा सन्नामवीक्षगाम्
समुन्नेष्य इति दध्यौ दियाचिरम् जतो वेक्षितिर्वाद्भिः प्लाव्यमाना रसां गता अथात्र किमनुष्ठेयम् अस्माभिः सर्गयोजितैः यस्याहं हृदयादासं स ईशो विदधातु मे इत्यविद्यायतो नासा विवरात् सहसा नघ वराहतो को निरगादङ्गुष्ट परिमानकः तस्याविपश्यतः खस्तः क्षणेन किल भारत गजमात्र प्रववृदे तदद्भुतमभून्महत् परीचिः प्रमुखैर्विप्रैः कुमारैर्मनुना सह दृष्ट्वा तत्सौकरं रूपं तर्कयामास चित्रधा श्री हरये नमः।